Shri Krishna Sharanam Mama Gopika Jeevana Smaranam Govinda Govinda Sadgurunath Maharaj Ki Jai. Shuklam Bharadharam Vishnum Shashivarnam Chaturbhujam Prasanna Dhyahet Sarva Vignopashantahe. Namo Namah Sadgurubhya Sadgurubhyo Namo Namah. Namo Namah Sadgurubhya Sadgurubhyo Namo Namah. Satchidananda Rupaya Vishwotpatyadi Hetave Tapatraya Vinashaya Shri Krishnaya Vayam Numah. यं प्रव्रजन्तमनुपेतमपेतकृत्यं त्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतां तमोन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनाम् योगीन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे संसारसर्पदष्टं यो विष्णुरातमहूमुचित कालव्यालमुखग्रास त्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम् एतस्मादपरं किञ्चित् मनःशुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत् ज्ञानवैराग्यसम्पूर्णान् हरिभक्तिपरायणान् पूर्वाचार्यातहं वन्दे सम्प्रदायप्रवर्तकान् भगवन्नाम साम्राज्ये लक्ष्मी सर्वस्व विग्रहं श्रीमद्बोधेन्द्र योगीन्द्र देशिकेन्द्रम् उपास्महे कलिकालोचितं धर्मं नाम संकीर्तनात्मकं निर्णेतुमवतीर्णं तं प्रेमिकं सद्गुरुं भजे हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषिभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखात् अमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवन स्मरणं गोविन्दा गोविन्दा सद्गुरुनाथ महाराज की जय. Good afternoon, everyone. Welcome to the class. So what we'll do is we still have about 24 stanzas of 14 left, right? So we'll finish that. But before that, let me complete the meaning. We stopped around 20 in the meaning on 14th the chapter. We'll finish that. We'll then complete the 24 stanzas and then we'll go to the review today. So in the last class, right, we kind of saw two things. One is we saw the message that Narada gave to Yudhishthira and Sanjaya about what happened to Dhritarashtra, Gandhari, and Vidura and everything. And then this 14th chapter talked about how Arjuna had gone to Dwaraka to just check on things. And then it's been 7 months and Arjuna has not come back. And the 7 months that Arjuna has not come back,
Yudhishthira begins to see a lot of inauspicious things. So that's what we were covering from 5 to 20 or something like that. Yudhishthira was talking about how, the wind is blowing violently. He's hearing howling noises. The sun's rays are declining. The climate shift is happening. And then he's seeing, the cows are not giving enough milk. The calves are not drinking the milk. And it gives about all these bad omens that he's actually beginning to see. And in the very end, Yudhishthira talks about that, that the disturbances that we are actually seeing Bhima are not ordinary disturbances, right? So because there could be some omens which may tell that something bad is going to happen to you or bad is going to happen to the community or the kingdom or the family. But he says the omens I'm seeing are not of that scale. This is of grandeur scale, way bigger scale. So this just makes me indicate that, like Narada was saying, the Lord who was walking with us on this earth, maybe that's an indication of maybe that is no longer going to be the case. So that's what I'm getting very worried about. So that's where kind of we left that Yudhishthira Bhima conversation around 20, right? So continuing from there, so as Yudhishthira is discussing all of this to Bhima, that's when Arjuna is coming back from Dwaraka. So when Arjuna comes back, and Arjuna falls on Yudhishthira's feet, Yudhishthira immediately sees that his face is very, dejected, right? He's extremely sad, and there's actually tears coming out of Arjuna's eyes. So having seen this, Yudhishthira begins to wonder that something is not right. But of course, sometimes you don't want to go to the end news right away, right? Because you're worried of what you're going to hear. So Yudhishthira first starts off, and that goes from all the way from 25, where it says Yudhishthira Vacha, to all the way to the end of the chapter. Yudhishthira goes about inquiring about everybody. So he starts off by saying, the Bhoja, Dasharha, all these names are going to come, right? So he says, how about our grandfather? All these people are still alive. So Shura Sena, he's still alive, who is Yudhishthira's grandfather. He's there. He's asking, how about my maternal uncle Vasudeva? Vasudeva is still alive, right? He's saying, how is Vasudeva doing? How are all his brothers doing? Are they all doing good? How about Devaki? And Vasudeva has 7 wives. So Devaki, Rohini, and a few others. He says, how are those wives doing? How are their children doing? Right? And then he comes to talk about Ugrasena, who's Kamsa's father, right? He's saying, how is because all of them are staying with Krishna in Dwaraka. So Yudhishthira inquires, saying, how is Ugrasena doing? How are their sons, other Kritavarma and all these other people doing? How is Balarama doing? How is Pradyumna doing? How is Aniruddha doing? So Krishna's lineage, right? He's kind of asking about all of that. Then he asks about how is Samba, who's Jambavati and Krishna's son, how is he doing? Rishabha, all the other children of Krishna. Yudhishthira is inquiring about all of them. Then he asks about Krishna's dear friends. So he talks about Shrutadeva, Uddhava, Nanda, Sunanda, all of these other friends of Krishna who are there with Krishna at this point in time. He says, how are they doing? Then he comes to Balarama. He says, how is Balarama doing? Balarama is always there taking care of the welfare of Krishna. He's always around Krishna. So how is Balarama doing? And then finally, somewhere, in 34, 35, Yudhishthira is asking Arjuna, finally, how is Govinda, the one who actually gives pleasure, who protects the cows? And like we said, Govinda has 2 meanings. One is protecting the cows and also protecting the senses, also protecting the Vedas. So all of these things. So the one who takes care of all of these things, how is that Govinda doing? I'm sure he's happy, surrounded by his companions and friends and everybody else, right? And then he talks about how, Krishna and Balarama are here taking care of the welfare of everybody. I hope everybody equally are taking care of their welfare and taking care of them. Then he inquires about the wives of Krishna, all of the wives of Krishna. So similarly, he goes on about inquiring about all of these people, right? Once he finishes inquiring all of these people, Arjuna is not answering. Arjuna is just crying, right? He's in a very sad state. So at the time, Yudhishthira is getting confused. So he then asks Arjuna, when I look at you, Arjuna, he says the luster, the tejas in you is gone, right? I don't see the tejas in you anymore. So the tejas in you is gone. It could be for several reasons. Your body luster, your tejas is all gone. You become weak. And this could be because you've been away for 7 months from home. So maybe, did people not take care of you properly? Did you not eat properly, right? So that's why everywhere here he'll be kachit, kachit, that word will keep coming in every stanza. It's kind of asking whether something is a problem, what happened, right? Whether, that whether. So he kind of keeps asking through all of that stuff. So he says, did somebody disrespect you? See, one is physical luster because you're not eating, you're tired, you're sick, all of that stuff.
Second is a mental aspect, right? Somebody insulted you, somebody is not taking care of you properly. You have mental agony. That also causes the body luster to go away. So he asks, is it because of all of those things happening, And as a king, right, Yudhishthira's brother, you are supposed to take care of a lot of people. So sometimes if you don't take care of who you are supposed to take care of, then that also might result in a lot of sadness, right? He says, is that any of that the reason that you have not been able to take care of people? So he gives a lot of these examples. And finally, in the very last stanza, I mean, he kind of goes through a lot of examples, right? Did you insult somebody? Did you not take care of women? Did you have contact with people you are not supposed to have contact with, right? With women and everything. So what is causing this luster of you to go down? And last sentence, last stanza in this, he says, is in this Hridaye Natma Bandhuna, the one who's so close to us, who's our Atma Bandhuna, who's always in our heart, our most dear friend, right? Krishna, has he left a void in your heart? Because he says, I've never seen you being so lusterless, so lacking luster. It could be for any reasons, but you're so, down here. I think this amount of void is only possible if I can only guess that Krishna has left a void. Has that happened, right? So that's the last question that Yudhishthira asks, and then this chapter comes to an end, right? And then the next chapter, Arjuna is going to give his response, right? And in the 15th one. Okay, so with that, we'll continue our from 21st. So Srividya, you can be a student, and Vijaya, you can be a student. Okay? So we start from 21. Manya etair mahot pataihi. So put a visarga, comma there, pataihi. The next word on top of that, Noonam, there's a ir that goes away. Noonam Bhagavatam. Rajeshi, 21 was done. 21 was 21 done. was done. Okay, sorry. Okay. Yeah. 22. Okay. Iti chintayatas tasya, comma, drishtarishtena chetasa, rajñah pratyagamat brahman, comma, yadu puryah kapi dvajah. इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मन् यदुपुर्याः कपिध्वजः इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मन् यदुपुर्याः कपिध्वजः इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मन् यदुपुर्याः कपिध्वजः इति चिन्तयस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मन् यदुपुर्या कपिध्वजः इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मन् यदुपुर्या कपिध्वजः तं पादयोर nipatitam, so that ma put a im, nipatitam, comma. Next word starts with a ayata purvamaturam, adho badanam abhindun, you can break at that ma, badanam abhindun, comma, srijantam nayanabjayoho. Tam padayor nipatitam, ayata purvamaturam, adho badanam abhindun, srijantam nayanabjayoho. तं पादयो निपतितम् अयता पूर्वमातुरम् अधोवदनम् अपिन्दून् सृजन्तं नयनाब्जयोः तं पादयोर्निपतितम् अयता पूर्वमातुरम् अधोवदनम् अपिन्दून् सृजन्तं नयनाब्जयोः तं पादयोर्निपतितम् अयता पूर्वमातुरम् अधोवदनम् अभिपिन्दुन् सृजन्तं नयनाब्जयोः. Vijay, on the second line left, ib sound, not full ba, abhindun. Abhindun. Okay. Tam पादयोर्निपतितम् अयता पूर्वमातुरम् अधोवदनम्
अब्बिन्दुन् सृजन्तं नयनाब्जयोः Vilokyod vigna. You can break it like that. Vilokyod vigna hridayo, comma. Vichayam anujam nripaha. Prichhati sma suhrun madhye, comma. Samsmaran naraderitam. विलोक्योद्विग्नहृदयो विच्छायमनुजं नृपः पृच्छति स्म सुहृन्मध्ये संस्मरन्नारदेरितम् विलोक्योद्विग्नहृदयो विच्छायम् अनुजं नृपः पृच्छति स्म सुहृन्मध्ये संस्मरन्नारदेरितं विघ्नहृदयो विच्छायम् अनुजं नृपः पृच्छति स्म सुहृन्मध्ये संस्मरन्नारदेरितम् विलोक्योद्विग्नहृदयो विच्छायम् अनुजं नृपः पृच्छति सिंह सुहृन्मध्ये संस्मरन्नारतेरितं विलोक्योद्विग्नहृदयो विच्छायम् अनुजं नृपः पृच्छति सिंह सुहृन्मध्ये संस्मरन्नारधीरितम्. Vijay, on the second line, second word, sma. Prichhati sma. Yeah. Prichhati sma suhृन्मध्ये. Okay. Yudhishthiro vacha kachit anartha puryamnaha. So this is where, like I said, the word kachit will keep coming in every stanza, so you can just break that easily. Kachit anartha puryamnaha, comma. Swajanas sukhamasate madhu bhoja dasharharha, double ir, put a plus, satvatandhaka vrishnayah. युधिष्ठिरौ उवाच कच्चित् आनर्तपुर्याम्नः स्वजनः सुखमासते मधुभोजदशार्हार्ह सात्वतान्धकवृष्णयः. युधिष्ठिर उवाच कच्चित् अनर्थपुर्याम्नः स्वजना सुखमासते मधुभोजदशार्हाः सात्वतान्तकवृष्णयः. And the first word kachit anartha. Anartha, okay. युधिष्ठिर उवाच कच्चित् आनर्तपुर्याम्नः स्वजना सुखमासते मधुभोजदशार्हाः सात्वतान्धकवृष्णयः. युधिष्ठिर उवाच कच्चित् आनर्तपुर्याम्नः स्वजना सुखमासते मधुभोजदशार्हार्ह सात्वतान्तः वृष्णयः. युधिष्ठिर उवाच कच्चित् आनर्तपुर्याम्नः स्वजना सुखमासते मधुभोजदशार्हार्ह सात्वतान्तः वृष्णयः. And the Yudhishthir Vacha, the one it's Yudhishthir Uvacha, right? But when you're saying it together, it is like R and U will come together, so Ru. So Yudhishthira Uvacha. Oh, Yudhishthira Uvacha. Okay. Shuro Mata Mahah. Mahaha is that, but the sound comes. Mata Mahah Kachite, comma. Swastyaste Vata Marishah. Matulas Sanujah Kachite, comma. Kushalyanaka Dhundubihi. So again, referring to the Shurasena, and Vasudeva is Anaka Dhundubihi. That's like the drums. He plays drums very well. So he's called Anaka Dhundubihi. Shuro Matamaha Kachite Swastyaste Vathama Rishaha Matulas Sanujah Kachite Kushalyanaka Dhundubihi. शूरो मातामहः कच्चित् स्वसत्यास्ते वाथमारिषः मातुलसानुजः कच्चित्
कुशल्यान्नकदुन्दुभिः The first line, middle word, swastyaste, is and it are half, swastyaste. स्वस्यास्ते ओके स्वस्त्यास्ते शूरो मातामहः कच्चित् स्वस्त्यास्ते वाथमारिषः मातुलः सानुजः कच्चित् कुशल्यान्नकदुन्दुभिः सूरो मातामह कच्चित् स्वस्त्यास्ते वादमारिषः मादुलसानुज कच्चित् कुशल्यानक दुन्दुभिः सूरो माधामह कच्चित् स्वस्त्यास्ते वादमारिषः मादुलसानुज कच्चित् कुशल्यानक दुन्दुभिः Vijaya, first word, first letter, a sha sound, shuro. Shuro. Sapta, Rajesh, quick question. The meaning of the word kachid is what? Is it how like are you kind of? like whether, like when you ask, Oh, whether. Okay. whether somebody is good. Yeah, So, thank you know, you. Sapta swasaras tat patnyo, comma, matulanyas sahatmajaha asate sasnushaha, that visarga you have to say, sasnushaha kshemam, comma, devaki pramukha swayam. सप्तस्वसारस्तत्पत्न्यो मातुलान्यः सहात्मजाः आसते सस्नुषाः क्षेमं देवकी प्रमुखा स्वयम्. सप्तस्वरास्तत्पत्न्यो मातुलान्यः सहात्मजाः आसते सस्नुषाः क्षेमं देवकी प्रमुखा स्वयम्. In the first line, swasaras tatpatnyo. सप्तस्वासारस्तत्पत्न्यो मातुलान्यः सहात्मजाः आसते सस्नुषाः क्षेमं देवकी प्रमुखा स्वयम्. And kshemam kapram the pause, okay. ராஜேஷ் இருக்கு பேசுனா பத்னியோன்னு கொடுத்திருக்கேன் என்னோட பேப்பர்ல பத்னியான்னு மாத்திக்கணுமா Patnyo. பத்னியோதோ ஓகே Okay. ஓகே சரி सप्तस्वसारतत्पत्न्यो मादुलान्य सहात्मजाः आसते सस्नुषाः क्षेमं देवकी प्रमुखा स्वयं सप्तस्वसारतत्पत्न्यो मातुलान्य सहात्मजाः आसते सस्नुषाः क्षेमं देवकी प्रमुखा स्वयं. Kachit rajahuko, so you can say that together. Kachit rajahuko. This word, you cannot break it in the middle, so it's the whole line, you have to say it continuously. Jivat yasat, that's one word. Jivat yasat putrosya chanujaha hridikas sasuto akruro, but that S symbol is there. Sasuto kruro, comma, jayanta gada saranaha. कच्चित् राजाहुको जीवत्यसत्पुत्रोऽस्य चानुजः हृदीकः ससुतो क्रूरो जयन्तगदसारणाः. कच्चित् राजाहुको जीवत्यसत्पुत्रोऽस्य चानुजः हृदिकः ससुतो क्रूरो जयन्तगदसारणाः. कच्चित् राजाहुको जीवत्यसत्पुत्रोऽस्य चानुजः हृदिकः ससुतो क्रूरो जयन्तगदसारणाः. कच्चित् राजाहुको जीवत्यसत्पुत्रोऽस्य सानुजः हृदीकः ससुतो क्रूरो जयन्तगदसारणाः. कच्चित्
कुको जीवत्यः सत्पुत्रोऽस्य सानुजः रुधिगससुतो क्रोरो जयन्तकदसारणाः Asate kushalam kachit. So the de word that is there, we're going to break it. Kachit, comma. Next word starts with a ye. Ye cha shatru jidadayah. Kachidaste sukham ramo, comma. Bhagavan satvatam prabhu. Asate kushalam kachit. Ye cha shatru jidadayah. Kachidaste sukham ramo. Bhagavan satvatam prabhu. आसते कुशलं कच्चित् ये च शत्रुजितादयः कच्चिदास्ते सुखं रामो भगवान् सात्वतां प्रभुः आसते कुशलं कच्चित् ये च शत्रुजितादयः कच्चिदास्ते सुखं रामो भगवान् सात्वतां प्रभुः आसते कुशलं कच्चित् एष शत्रुजितादयः कच्चिदास्ते सुखं रामो भगवान् सात्वतां प्रभुः आसते कुशलं कच्चित् एष शत्रुजितादयः कच्चित् आस्ते सुखं रामो भगवान् सात्वतां प्रभुः प्रद्युम्नः सर्ववृष्णीनां सुखमास्ते महारथः गंभीररयो अनिरुद्धो but that comes together गंभीररयो अनिरुद्धो वर्धते भगवानुत प्रद्युम्नः सर्ववृष्णीनां सुखमास्ते महारथः गंभीररयो निरुद्धो वर्धते भगवानुत प्रद्युम्नः सर्ववृषणीनां सुखमास्ते महारथः गम्भीररयोर्निरुद्धो वर्धते भगवानुत And the first line la vrishneenam ish sound. वृष्णीना ओके प्रद्युम्नः सर्ववृष्णीनां सुखमास्ते महारथः गम्भीररयोर्निरुद्धो वर्धते भगवानुत प्रद्युम्न सर्ववृष्णीनां सुखमास्ते महारथः गम्भीररयो नृत्तो वर्तते भगवानुत प्रद्युम्न सर्ववृष्णीनां सुखमास्ते महारथः गम्भीररयो नृत्तो वर्तते भगवानुत Sushenash charu deshnascha. So ish and cha in both places. Sushenash charu deshnascha, Sambo jambavati sutaha. Anyecha karshni pravaraha, Saputra rishabhadayah. सुषेणश्चारु देष्णश्च साम्बो जाम्बवती सुतः अन्ये च कार्ष्णिप्रवराः सपुत्रा ऋषभादयः सुषेणश्चारुदेष्णश्च साम्भो जाम्बवती सुतः अन्ये च कार्षणी प्रवराः सपुत्रा वृषभादयः सुषेणश्चारुदेशनश्च साम्भो जाम्बवती सुतः अन्ये च कार्ष्णी प्रवराः सपुत्रा ऋषभादयः शुषेणश्चारुतेष्णश्च साम्बो जाम्बवती सुतः अन्ये च कार्ष्णीप्रवराः सपुत्रा वृषभादयः शुषेणश्चारुतेष्णश्च साम्बो जाम्बवती सुतः अन्ये च कार्ष्णीप्रवराः सपुत्रा वृषभादयः तथैवानुचराः शौरेः श्रुत देवोद्धवादयः श्रुत देव
Uddhava Adayah, that's the two names, Shrutadeva and Uddhava, but they'll kind of, we can't break it. So Shrutadevo Dhavadayah, Sunanda Nanda Shirshanyaha. So put a visarga and comma there, add the visarga, Shirshanyaha, comma. Ye Chanye Sattva तथैवानुचरा शौरेः श्रुतदेवो धवादयः सुनन्दनन्दशीर्षण्याः ये चान्ये सात्वतर्षभाः तथैवानुचराः शौरेः श्रुतदेवोद्धवादयः शीर्ष्णयाः ये चान्ये सात्वतर्षभाः under the second line शीर्षण्याः शीर्षण्याः तथैवानुचराः शौरेः श्रुतदेवोद्धवादयः सुनन्दनन्दशीर्षण्याः ये चान्ये सात्वतर्षभाः तथैवानुचरा सौरेः श्रुतदेवोद्धवादयः सुनन्दनन्दशीर्षण्याः येषान्ये सात्वतर्षभाः तथैवानुचरा सौरेः श्रुतदेवोद्धवादयः नन्दशीर्षण्याः ये चान्ये सात्वदर्शभाः अपि स्वस्थ्यासते सर्वे. So isn't it there? I have Swasthyasate. a question, Rajesh. In the last line, Sunanda Nanda Shishanya, நீங்க விசர்கா இருக்குன்னு சொன்னேன். இந்த bookல இல்ல, so can I say the whole line together? If you're not pausing that, you say the whole line. Sunanda Nanda Shirshanya ye chanye sattva. Okay. Api swasthyasate sarve, comma, Rama Krishna bhujashrayaha, api smaranti kushalam, so that ma you break it, kushalam, comma, asmakam bhadda sauhridaha. Api swastyasate sarve Rama Krishna bhujashrayaha, api smaranti kushalam, asmakam baddha sauhridaha. अपि स्वस्त्यासते सर्वे रामकृष्णभुजाश्रयाः अपि स्मरन्ति कुशलम् अस्माकं बद्धसौहृदाः अपि स्वस्त्यासते सर्वे रामकृष्णभुजाश्रयाः अपि स्मरन्ति कुशलम् अस्माकं बद्धसौहृदाः अभिस्वस्त्यासते सर्वे रामकृष्णभुजश्रयाः अभिस्मरन्ति कुशलम् अस्माकं बद्धसौहृदाः अभिस्वस्त्यासते सर्वे रामकृष्णभुजाश्रयाः अभिस्मरन्ति कुशलम् अस्माकं भक्तसौहृदाः भगवानपि गोविन्दो, कॉमा, ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरे सुधर्मायां, कॉमा, सुखमास्ते सुहृद्भृतः. भगवानपि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरे सुधर्मायां सुखमास्ते सुहृद्भृतः. भगवानपि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरे सुधर्मायां सुखमास्ते सुहृद्वृतः. भगवानपि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरे सुधर्मायां सुखमास्ते सुहृद्वृतः. भगवान् अभि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरे सुधर्मायां सुगमास्ते सुहृद्वृतः. भगवान् अभि गोविन्दो
ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरेषु धर्मायां सुगमास्ते सुहृदः मङ्गलाय च लोकानां क्षेमाय च भवाय च आस्ते यदु कुलाम्बोधौ. So that dha and va that is there, you first put a dhau, kulambodhau, comma. The va will go away, it will become a. So adhyonanta sakaf puman. So just next to 10, just to one time. मङ्गलाय च लोकानां क्षेमाय च भवाय च आस्ते यदुकुलाम्बोधौ आद्योऽनन्तसखः पुमान्. मङ्गलाय च लोकानां क्षेमाय च भवाय च आस्ते यदुकुलाम्बोधौ आद्योऽनन्तसखः पुमान्. मङ्गलाय च लोकानां क्षेमाय च भावाय च आस्ते यदुकुलाम्बोधौ आद्योऽनन्दसः पुमान्. The first line la bhavaya cha. Last भवाय. word. Okay. Yat bahu danda guptayam, swapuryam yadavorchitaha क्रीडन्ति परमानन्दं, महापौरुषिका इव. यद्बाहुदण्डगुप्तायां स्वपुर्यां यदवोर्चिताः क्रीडन्ति परमानन्दं, महापौरुषिका इव. यद्बाहुदण्डगुप्तायां स्वपुर्यां यदवोर्चिताः क्रीडन्ति परमानन्दं महापौरुषिका इव. यद्बाहुदण्डगुप्तायां स्वपुर्यां यदवोर्चिताः क्रीडन्ति परमानन्दं महापौरुषिका इव. यत् पाद शुश्रूषण मुख्य कर्मणा, सत्यादयो द्व्यष्ट सहस्र योषितः निर्जित्य संख्ये त्रिदशांस्तदाशिषो, हरन्ति वज्रायुध बल्लभोचिताः. So it's referring to all the queens, because dvi ashta means 8, 2 times 8, sahasra means 16,000. So 16,000 queens, wives of Krishna, how are they doing? यत्पादशुश्रूषणमुख्यकर्मणः सत्यादयो द्व्यष्टसहस्रयोषितः निर्जित्य संख्ये त्रिदशांस्तदाशिषो हरन्ति वज्रायुधवल्लभोचिताः. यत्पादशुश्रूषणमुख्यकर्मणा सत्यादयो द्व्यष्टसहस्रयोषितः निर्जित्य संख्यो त्रिदशास्तदाशिषो हरन्ति वज्रायुधवल्लभोचिताः. यत्पादशुश्रूषणमुख्यकर्मणा सत्यादयो द्व्यष्टसहस्रयोषितः निर्जित्य संख्ये त्रिदशांस्तदाशिषो हरन्ति. तदाशिषो वरैकुम halfway. So okay. निर्जित्य संख्ये त्रिदशांस्तदाशिषो हरन्ति वज्रायुधवल्लभोचिताः. அந்த ஒரு வேர்ட் மட்டும் விஜயா, त्रिदशांस्तदाशिषो. त्रिदशांस्तदाशिषो. Okay. Correct. And the isu varaikkum is one word, त्रिदशांस्तदाशिषो. Oh, okay. त्रिदशांस्तदाशिषो. Okay. Yad bahu dandabhyudayanu. So this word cannot break it. So yad bahu, from up to that bahu is one word, then the whole word you have to say it together. Dandabhyudayanu jivino. Okay, one word, comma. Yadu pravira hyakuto bhaya muhuhu
adikramantyangri-bhirahrutam. So even this you cannot break it. So adikramantyangri-bhirahrutam balat, comma, sabham sudharmam sura sattamochitam. Some of these words, because of sandhi, we cannot split it. So yad bahudandapyudayanu yadupravirahyakuto bhayamuhu adikramantyangri-bhirahrutam balat sabham sudharmam surasattamochitam. यदबाहुदण्डाभ्युदयानुजीविनो यदुप्रविराह्य कुतो भयामुहुः अधिक्रमन्त्यङ्घ्रिभिराहृतां बलात् सभां सुधर्मा सुरसत्तमोचिताम्. And the first letter mattum, first word yad bahu. Okay. यद्बाहुदण्डां युधयानुजीविनो प्रवीराह्यकुतो भयामुहुः अधिक्रमन्त्याङ्घ्रिभिराहृतां बलात् सभां सुधर्मां सुरसत्तमोचिताम्. One time for next. Yeah, anyway, go ahead. Het bahudanda yudayanu yedu pravira kyafuto bhaya muhuhu adikramanti angri briharutam balat sabham sudharmam surasattamochitam. Vijay, second line la balat is the halfway point. Okay, after balat is the comma. Okay. And the way you broke it, like adikramantyangri kramanti angri bhirahrutam is right, but on the t and a generally you don't say it separately. That's why it becomes tya there. So adikramantyangri bhirahrutam is the right way to say it. Oh yeah. The ya sound has to come, but the actual word is adikramanti angry are the two words. ஆமா அப்படித்தான் பிரிச்சிருக்கீங்க. But you can't split it that way because of the sandhi. It will become one word. Okay. Adikramantyangri prahahrudam balat. Correct. Yeah. Okay. 39. So from 39 is where 39 to 44 is where Yudhishthira is asking the questions to Arjuna directly. I mean about Arjuna. Kachitte namayam tatha, comma, bhrashta teja vibhasi me alabdha manovajñatah, comma, kimva tata chiroshitah. Kachitte namayam tata bhrashta teja vibhasi me alabdha manovajñatah kimva tata chiroshitah. कच्चित्ते नामयं तात भ्रष्टतेजा विभासि मे अलब्धमानो वज्ञातः किं वा तात चिरोषितः. Kim va tat. Angin tat. Okay. किं वा तात चिरोषितः. Kachitte namayam tata bhrishta teja vibhashi me alaptamano vajñatah kim va tata chiroshitah. Kachinnaabhi hatho bhavaihi, comma, shabdadibhir amangalaihi. You can break it that ra if you want. Shabdadibhir amangalaihi. Na dattam uktam artibhya. So three parts there if you want to break it. Dattam uktam artibhyah. So add a visarga there and comma if you're pausing. If you're not pausing, you don't have to add the visarga. So artibhyah, comma, ashaya yat pratishrutam. Kachinnabihato bhavaihi shabdadibiramangalaihi na dattamuktamartibhyah ashaya yat pratishrutam. कच्छिन्नाभिहतो भावैः शब्दादिभिरमङ्गलैः न दत्तमुक्तमर्तिभ्यः आशया यत्प्रतिश्रुतम्. Kachinnabihato bhavaihi shabdadibir amangalaihi na tattam uktam artibhyah asaya yat
प्रतिश्रुतम् कच्चित् त्वं ब्राह्मणं बालं गां वृद्धं रोगिणं स्त्रियं शरणोपसृतं सत्वं नात्याक्षीः शरणप्रदः कच्चित् त्वं ब्राह्मणं बालं गां वृद्धं रोगिणं स्त्रियं शरणोपसृतं सत्वं नात्याक्षीः शरणप्रदः कच्चित् त्वं ब्राह्मणं बालं गां वृद्धं रोगिणं स्त्रियं शरणोपसृतं सत्वं नातयाक्षीः शरणप्रदः. The second line, the tha is only it, natyakshis. नात्याक्षीः. Okay. कच्चित् त्वं ब्राह्मणं बालं गां वृद्धं रोगिणं स्त्रियं शरणोपसृतं सत्वं नात्याक्षीः शरणप्रदः Kachit tvam nagamo gamyam vasat kritam striyam parajito vata bhavan. So you have in and then a no, right? So first you put a in, bhavan, next word starts with a no. Notamair nasamaif pati. Kachit tvam nagamo gamyam vasat kritam striyam parajito vatha bhavan notamair nasamaif pati. Okay. कच्चित् त्वं नागमो गम्यां वासत्कृतां स्त्रियं पराजितो वात भवान् नोत्तमैर्नासमैः पति. कच्चित् त्वं नागमो गम्यां वासत्कृतां श्रियं पराजितो वाद भवान् नोत्तमैर्नासमैः पति Api swit paryap bhunkthastvam, one word, sambhojyan vruddha balakan jugupsitam karma kinchit, kritavanna yadakshamam. So double na there, kritavanna. Api swit paryabhunktastvam sambhojyan vruddha balakan jugupsitam karma kinchit kritavanna yadakshamam. अपि स्वित्पर्यभुक्तास्त्वं सम्भोजयान् वृद्धबालकान् जुगुप्सितं कर्म किञ्चित् कृतवान् यतक्षमम्. अभिस्वित्पर्यपुङ्क्तास्त्वं सम्भोज्यान् वृद्धबालकान् जुगुप्सितं कर्म किञ्चित् कृतवान् यदक्षमम्. The last line he's saying, have you done something so bad, right? Because you could be mentally anguished because you've done really bad things. He's saying, have you done something which cannot even jugupsitam, which is such a secret that you can't even reveal how bad a thing you have committed? Have you done something which is yet akshamam, which is unpardonable? Have you committed any crime like that which you cannot even disclose to me, right? Because of which you are so dejected. Kachit preshtha tamenatha, हृदयेनात्म बंधुना शून्योस्मि रहितो नित्यम मन्यसे तेन्यता न रुक. So here it's which is preshtatamena, the one who's the most dearer, right? Preshtam is the topmost, the one who's the most dearer, who is hridayena atma bandhuna, who is our own friend, our like kind of soulmate kind of a person, right? Atma bandhuna, who is now left a void. Shunyam is a void, right? Zero. So one who is actually left a void in your mind, because of which you are in such a distress. Kachit preshthatamenatha hridayenatma bandhuna शून्योस्मि रहितो नित्यं मन्यसे तेन्यथा न रुख. कच्चित् प्रेष्ठतमेनाथ हृदयेनात्मबन्धुना शून्योऽस्मि रहितो नित्यं मन्यसे तेन्यथा न रुक्. कच्चित् प्रेष्ठतमेनाथ हृदयेनात्मबन्धुना शून्योऽस्मि रहितो नित्यं
मन्यसे धेन्यथा नरुक् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरवितर्को, neither say युधिष्ठिरवितर्को or युधिष्ठिरवितर्को नाम चतुर्दशोऽध्यायः. Rajesh, don't we have to say the Naimishiyopakhyaನ here? No, it's nice because here because the entire conversation is happening between Yudhishthira and Arjuna. Here is no Sutta Uvacha in this, right? I'm assuming. Oh, it starts. Oh, yeah, it starts, but somehow it is not there in this book. Yeah, it is not in there in this my book. Does your book have it? No. So I thought we have to put it all for all chapters. No, I think most of the chapters it has Naimishiyopakhyaane, but in this one it does not have. This particular one does not have Naimishiyopakhyaane. Okay, my book is missing it in most of the chapters. Okay. Even the next one does not have. So, okay. Thank you. Oh, sorry. इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरवति तर्को नाम चतुर्दशयोऽध्यायः. And the word Yudhishthir Avitarko. Okay. Yudhishthir Avitarko. Oh, ungaludhu illa Vijay, right? Okay. சொல்லணுமா நானு இது ஸ்ரீமத் பாகவதே மகாபுராணே பாரமஹம்ஸ்யாம் சம்ஹிதாயாம் பிரதமஸ்கந்தே யுதிஷ்டிர் அவிதர்கோ சதுர்தசயோத்யாயः. Okay. All right. So we'll start. I think we're starting with. We'll see how much we can finish today. The rest of the stuff will continue later. And next class, I told Priya, Arun, and Sabita will do the 14th half because they were not here. I think even Shobha is also not on. Okay. Anyway, we'll figure that out. Okay. Priya, you can start. ॐ हरे नमः। अथ सप्तमोऽध्यायः। शौनक उवाच निर्गते नारदे सूत भगवान् बादरायणः श्रुतवांस्तदभिप्रेतं ततः किम् अकरोद्विभुः। सूत उवाच ब्रह्मनद्यां सरस्वत्याम् आश्रमः पश्चिमे तटे शम्याप्रास इति प्रोक्तः ऋषीणां सत्रवर्धनः। तस्मिन् स आश्रमे व्यासो बदरीखण्डमण्डिते उपस्पृश्य प्रणिदध्यौ मनस्वयं भक्तियोगेन मनसि सम्यक् प्रणिहिते मले अपश्यत् पुरुषं पूर्वं मयां च तदपाश्रयां यया सम्मोहितो जीव आत्मानं त्रिगुणात्मकं परोऽपि मनुतेनर्थं तत्कृतं चाभिपद्यते अनर्थोपशमं साक्षात् भक्तियोगमथोक्षजे लोकस्याजानतो विद्वान् चक्रे सात्वतसंहितां यस्यां वै श्रूयमाणायां कृष्णे परमपुरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापः ससंहितां भागवतीं कृत्वानुक्रम्य चात्मजं शुकमध्यापयामास निवृत्तिनिरतं मुनिः। शौनक उवाच स वै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वा बृहतीमेताम् आत्मा रामः समभ्यसत्। सूत उवाच आत्मा रामाश्च मुनयो निर्ग्रन्थाप्युरुक्रमे कुर्वन्त्यहैतुकीं भक्तिम् इत्थं भूतगणो हरिः हरेर्गुणाक्षिप्तमतिः भगवान् बादरायणिः अध्यगान् महदाख्यानं नित्यं विष्णुजनप्रियः परीक्षितोऽथ राजर्षेः जन्मकर्मविलापनं संस्थां च पाण्डुपुत्राणां कथोदयं यथामृते कौरवसृञ्जयानां वीरेष्वथो वीरगतिं गतेषु मृगोदरावित्थगदाभिमर्श भग्नोरुदण्डे धृतराष्ट्रपुत्रे भर्तुः प्रियं द्रौणिरिति स्म पश्यन् कृष्णासुतानां स्वपतां शिरांसि उपाहरद्विप्रियमेव तस्य तत् जुगुप्सितं कर्म विगर्हयन्ति माता शिशूनां निधनं सुतानां निशम्य घोरं परितप्यमाना
तदारुदद्बाष्पकलाकुलाक्षी तां सान्द्वयन्नाह किरीडमाली सताशुचस्ते प्रमृजामि भद्रे यद्ब्रह्मबन्धोश्चिर आततायिनः गाण्डीवमुक्तैर्विशिखैरुपाहरे त्वाक्रम्य यत्स्नास्यसि दत्तपुत्रा इति प्रियां वल्गुविचित्रजल्पैः सस्सान्द्वयित्याच्युतमित्रसूतः सस्सान्द्वयित्वाच्युतमित्रसूतः अन्वाद्रबद्धंशित उग्रधन्वा कपिध्वजो गुरुपुत्रं रथेन तमापतन्दं स विलक्ष्य दूरात् कुमारहोद्विग्नमनारथेन पराद्रवत्प्राणपरीप्सुरुर्व्यां यावद्गमं रुद्रभयाद्यथार्कः यदा शरणमात्मानम् ऐक्षदश्रान्तवाजिनम् अस्त्रं ब्रह्मशिरो मेने आत्मत्राणं द्विजात्मजः अथोपस्पृश्य सलिलं सन्ददे तत्समाहितः अजाननुपसंहारं प्राणकृच्छ उपस्थिते। ॐ गुरुभ्यो नमः। ततः प्रादुष्कृतं तेजः प्रचण्डं सर्वतो दिशं प्राणापदमभिप्रेक्ष्य विष्णुं जिष्णुरुवाचः। अर्जुन उवाच कृष्ण कृष्ण महाबाहो भक्तानामभयङ्कर त्वमेको दह्यमानानाम् अपवर्गोऽसि संसृतेः। त्वमद्यः पुरुषः साक्षात् ईश्वरः प्रकृतेः परः मायां युधस्य चिच्छक्त्या कैवल्ये स्थित आत्मनि स एव जीवलोकस्य मायामोहितचेतसः विदत्से स्वेन वीर्येण श्रेयो धर्मादिलक्षणम् तथायं चावतारस्ते भुवो भारजिहीर्षया स्वानां चानन्यभावानाम् अनुध्यानाय चासकृत किमिदं स्वित्कुतो वेति देवदेव न वेद्म्यहं सर्वतोमुखमायाति तेजः परमदारुणम्। श्रीभगवानुवाच वेत्तेदं द्रोणपुत्रस्य ब्राह्ममस्त्रं प्रदर्शितं नैवासौ वेदसंहारं प्राणबाध उपस्थिते न ह्यास्यन्यतमं किञ्चित् अस्त्रं प्रत्यवकर्षणम् जह्यस्त्रतेज उन्नद्धम् अस्त्रज्ञो ह्यस्त्रतेजसा। सूत उवाच श्रुत्वा भगवता प्रोक्तं फाल्गुनः परवीरः स्पृष्ट्वापस्तं परिक्रम्य ब्राह्मं ब्राह्माय सन्तते संहत्यान्योन्यमुभयोः तेजसी शरसंवृते आवृत्य रोदसीखं च ववृदादेर्कवन्निवत् दृष्ट्वास्त्रतेजस्तुतयोः त्रीन् लोकान् प्रदहन् महद दह्यमानः प्रजा सर्वाः सांवर्तकममं सदा प्रचोपप्लवमालक्ष्य लोकव्यतिकरञ्जतं मदं च वासुदेवस्य सञ्जहारार्जुनोद्वयं तद आसाद्य तरसा दारुणं गौतमीसुतं बबद्धामर्षदां राक्षः पशुं रशनया यथा शिबिराय निनीशन्दं दाम्ना बद्ध्वारिबुं बलात् प्राहार्जुनं प्रकुपितो भगवानम्बुजेक्षणः मैनं पार्थार्हसि त्रातुं ब्रह्मबन्धुमिमं जहि योऽसावनागसः सुप्तान् अवधिन्निशिबालकान् मत्तं प्रमत्तमुन्मत्तं सुप्तं बालं स्त्रियं जडं प्रपन्नं विरथं भीतं न रिपुं हन्ति धर्मविद स्वप्राणान् यः परप्राणैः प्रबुष्णात्यग्रिणः खलः तद्वदस्तस्य हि श्रेयो यद्दोषाद्याध्यतः पुमान् प्रतिश्रुतं च भवता पाञ्जल्यै शृण्वतो मम आहरिष्ये शिरस्तस्य यस्ते मानिनि पुत्रः तदसौ वध्यतां पाप आदत्तायात्मबन्धुः वर्तुश्च विप्रियं वीर कृतवान् कुलपांसनः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। एवं परीक्षता धर्मं पार्थः कृष्णे न चोदितः नैश्चत्तन्तुं गुरुसुतं यद्यप्यात्महनं महान् अथोपेत्य स्वशिबिरं
गोविन्दप्रियसारथिः न्यवेदयत्तं प्रियायै शोचन्त्या आत्मजान् हतान् तथा हृतं पशुवत्पाशबद्धम् अवाङ्मुखं कर्म जुगुप्सितेन निरीक्ष्य कृष्णापकृतं गुरोः सुतं वामस्वभावा कृपया नामं च उवाच सा हन्त्यस्य बन्धनानयनं सति मुच्यतामेषः ब्राह्मणो नितरां गुरुः सरहस्योद्धनुर्वेदः संयमः अस्त्रग्रामश्च भवता शिक्षिप्तो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोऽर्थं पत्न्यास्ते नन्वगादिवरसु सुहकृपि तद्धर्मज्ञ महाभाग भवद्भिः गौरवं कुलं वृजिनं नार्हति प्राप्तुं पूज्यं वन्द्यमभिक्षणक्षः मारोदितस्य जननी गौतमीपति देवता यताहं मृतवत्सार्ता रोदिम्यश्रुमुखी यैः कोपितं ब्रह्मकुलं राज्यन्यैर्जितात्मभिः तत्कुलं प्रदहत्याशु सानुबन्धं सुचार्पितं सुत उवाच धर्मं न्यायं सकरुणं निर्व्यलीकं समं महत् राजा धर्मसुतो राज्ञाः प्रत्यनन्दत्वचो द्विजाः नकुलः सह देवश्च युयुधानो धनञ्जयः भगवान् देवकी पुत्रो ये चान्ये याश्च योषितः तत्राहमर्चितो भीमः तस्य श्रेयान् वद स्मृतः न भर्तुर्नात्मनश्चार्तुते योहन् सुप्तान् शिशून् वृथा निशम्य भीमगदितं द्रौपद्याश्च चतुर्भुजः आलोक्य वदनं सख्युः इदमाह हसन्निव श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्यः आततायीवधार्हणः मयैवोभयम् आम्नातं परिपाह्यनुशासनं कुरु प्रतिश्रुतं सत्यं यत्तत् सान्त्वयता प्रियं च भीमसेनस्य पाञ्चाल्या मह्यमेव च सूत उवाच अर्जुनः सहसाख्याय हरेर्हार्दमथासिना मणिं जहारमूर्धन्यं द्विजस्य सह मूर्धजम् विमुञ्च्य रशनाबद्धं बालहत्याहतप्रभं तेजसा मणिना हीनं शिबिरान्निरयापयत् वपनं द्रविणादानं स्थानान्निर्यापणं तथा एष हि ब्रह्मबन्धूनां वधो नान्योऽस्ति दैहिकः पुत्रशोकातुरा सर्वे पाण्डवा सह कृष्णया स्वानामृतानां यत्कृत्यं चक्रुर्निर्हरणादिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे द्रौणी निग्रहो नाम सप्तमोऽध्यायः। अथ प्रथमस्कन्धः अष्टमोऽध्यायः सूत उवाच अदते सम्परेतानां स्वानामुदकमिच्छतां तादुं स कृष्णा गङ्गायां पुरस्कृत्य युयुस्त्रियः तेनिनीयोदकं सर्वे विलप्य सपृशं पुनः आप्लुता हरिपादाब्ज रजः पूतसरिज्जले
तत्रासीनं गुरुपतिं धृतराष्ट्रं सहानुजं गान्तारीं पुत्रशोकार्तां प्रदां कृष्णं च माधवः सान्त्वयामास मुनिभिः हतबन्धून् सुचार्पितान् भूतेषु कालस्य गतिं दर्शयन् प्रतिक्रियां साधयित्वा जातशत्रोः स्वं राज्यं कितवैर्हृतं गादयित्वा सथोराज्ञः कचस्पर्शक्षतायुषः याजयित्वा स्वमेस्तैस्तं त्रिभिरुत्तमकल्पकैः तद्यसः पावनं दिक्षु सदमन्योरिवादनोत् आमन्तर्य पाण्डुपुत्रांश्च सैनेया तव संयुतः द्वैपायनादिभिर्विप्रैः पूजितैः प्रतिपूजितः गन्तुं कृतमतिर्ब्रह्मन् द्वारकां रतमास्थितः उपलेपपितावन्तीम् उत्तरां भयविह्वलाम् उत्तरो उवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं त्वत् अभयं पश्ये यत्र मृत्युस्परस्परम् अभित्रवदि मामीश स्रस्तप्तायशो विपो कामं तकतु मां नाथ मामे गर्भो निबाध्यताम् सूत उवाच उपतार्य वसस्तस्याः भगवान् भक्तवत्सलः अभाण्डवमिदं कर्तुं द्रौणेरस्त्रम् अबुध्यत दर्ह्येवादमुनिश्रेष्ठे पाण्डवाः दर्हेयवादमुनिश्रेष्ठे पाण्डवाः पञ्चसायकान् आत्मनोऽभिमुखान् दीप्तान् आलक्ष्य अस्त्रान् युवातदुः व्यसनं वीक्ष्य तत्तेषाम् अनन्यविषयात्मनां सुदर्शनेन स्वास्त्रेण स्वानां रक्षां यतात् विभुः अन्तः सतः सर्वभूतानाम् आत्मा योगेश्वरो हरिः स्वमायया वृणोत्कर्पं वैराट्याः कुरुतन्तवे यत्यस्त्रं ब्रह्मशिरस्तु अमोघं चाप्रतीक्रियं वैष्णवं तेज आसाद्य समसां यद्ब्रहूत्वः मामं स्थाहये तत् आश्चर्यं सर्वाश्चर्यमये अच्युते य इदं मायया देव्या सृजत्यवतिहन्त्यजः ब्रह्मतेजो विनिर्मुक्तैः आत्मजैक्षक कृष्णया प्रयाणापि मुखं कृष्णम् इदमाह प्रदा सती कुन्दी उवाच नमस्ये पुरुषं द्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितं मायाजवनिकाच्छन्नम् अज्ञादोषजमव्ययम् न लक्ष्यसे मूढदृशाः नढो नाट्यतरो यथा तथा परमहंसानां मुनीनाम् अमलात्मनां भक्तियोगविधानार्थं गतं पश्येम हि स्त्रियः कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्क्रये यदा ऋषिकेश कलेन देवकी कंसेन रुद्धादि शिरं सुचार्पिता विमोचिताहं ससहात्मजो विभो द्वयैव नाथेन मुहुर्विभद्गणात् विषान्महाग्नेः पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रदः मृतेनेकमहारथास्तर्तो द्रौण्यस्त्रतश्चाम हरे विरक्षिताः विपदः सन्तु नः शश्वत् तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् अपुनर्भवदर्शकम् जन्मैश्वर्यश्रुतश्रीभिः एतमानः मदः पुमान् नैवार्हत्यभिधातुं वैद्वाम् अकिञ्चन गोचरम् नमो अकिञ्चन विद्याय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः मन्ये त्वां कालम् ईशानम् अनादिनिधनं विभुं समं सरन्तं सर्वत्र भूतानां यन्मितः कलिः
न वेद कश्चित् भगवं श्रीकीर्षितं तवेहमानस्य नृणां विडम्बनं न यस्य कश्चित् दयितोऽस्ति गर्हि चेत् त्वेषयश्च यस्मिन् विषमामधिर्नृणां जन्म कर्म च विश्वात्मान् अजस्या कर्तुरात्मनः दिर्यं ऋषिषु सायात् यादः सूत्तदत्यन्न विडम्बनं कोऽप्यात्तते त्वयि कृता कसिताम तावत्या दशाश्रुकलिलाञ्छन सम्प्रमाक्षं वक्त्रं निनीय भयभावनया स्थितस्य सामाम् विमोह यदि वीरपि यत्पिबेति केचित् आहुरजं जातं पुण्यश्लोकस्य कीर्तये यतोः प्रियस्यान्ववाये मलयस्येव सन्तनम् अपरे वसुदेवस्य देवज्ञां यासितो अप्यकात् अजस्त्वम् अस्य क्षेमाय वदाय च सुरद्विषां पारावतारणो यान्ये भुवो नावयिवो दतौ सिदन्त्या पूरिपारेण जातो ह्यात्मा पुवार्दितः भवे अस्मिन् कलिष्यमानानाम् अविद्या कामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निधि केचन शृण्वन्ति गायन्ति गृह्णन्त्यवीक्षणः सह स्मरन्ति नन्दन्ति तवेहितं जनाः तयैव पश्यन् यचिरेण दावहम् भवप्रवाहो परमं पदाम्बुजम् अभ्यत्यनस्त्वं स्वकृते हितप्रभो जिहाससि स्वित्सकृतो अनुजीविनः येषां न चान्यन् भवतः पदाम्बुजात् परायणं राजसूयोजितां हसां केवयं नामरूपाभ्यां यदुभिः पाण्डवाः भवतो दर्शनं यर्हि ऋषिकाणामिवेसितुः नेयं शोभिष्यते तत्र यते तानीं कदातर द्वत्पदैरङ्गितापादि स्वलक्षणविलक्षितैः इमे जनपदा श्रद्धाः शुभक् वौषति वीरुतः वनात्रिनत्युदन्वन्दो ह्यतन्ते तव वीक्षितैः श्रीहरे नमः श्रीकृष्णार्पणमस्तु नमः। अद विश्वेश विश्वात्मन् विश्वमूर्ते स्वखेषु मे स्नेहपासम् इमं चिन्ति दृढं पाण्डुषु वृष्णिषु त्वहि मे नन्यविषया मधुपते सकृत् रतिम् उद्वहता तत्तां गङ्गे वौघम् उदन्वती श्रीकृष्ण कृष्ण सहा वृष्णिरुष भवनि तृक्राजन्यवंशतहन अनुभवर्कवीर्य गोविन्द गोत्विज सुरार्तिहरावधार योगेश्वरा अखिल कुरु भगवन् नमस्ते। सूत उवाच हृदये तं कलपदैः परिणुता किलोदयः मन्तं जहास वैकुण्ठो मोहयन् इव मायया तां पाडमित्युभामन्त्र्य पर्विष्य गज साह्वयं श्रियश्च स्वभुरं यास्यन् ब्रह्मणाराज्ञा निवारितः व्यासात्यैरीश्वरेणाग्नैः कृष्णेन अद्भुतकर्मणा प्रबोधितो भीतिहासैः नाभूद्यद सुशार्पितः अहराजा धर्मसुतः चिन्तयन् सुहृदां वदम् प्राकृतेन आत्मना विप्राः स्नेहमोहवसंगतः अहो मे पश्यदाज्ञानं हृदि रूढं दुरात्मनः आरक्यस्यैव देहस्य बह्व्यो मे हौहिनीर्हताः पालद्विज सुहृन्मित्र पितृप्रातृ गुरुत्व
स्पृहः न मेष्यान् निरयान् मोक्षा हि अभिवर्षायुधायुधैः नैनो राज्ञप्रजापर्तुः धर्मयुक्ते वधो द्विषाम् इति मे न बोधाय कल्पते शासनं वचः स्त्रीणां मत्तद बन्धूनां द्रोहो यो सौहिहातिदः कर्मभिर्गृहे मेधियैः नाहं कल्पो व्यामोहितुं यदा पङ्घेन पङ्घां भाः सूरया वा सुराकृतं बोधहत्यां तदैवैकां न यज्ञैर्मार्ष्टुमर्हति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे अष्टमोऽध्यायः अथ प्रथमस्कन्धः अथ नवमोऽध्यायः सूत उवाच इति भीतप्रजाद्रोहात् सर्वधर्मविवित्सया ततो विनशनं प्राकात् यत्र देवव्रतोपदत् तदाधे प्राधर सर्वे सदस्वै स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्राः व्यासधौम्यादयस्तदा भगवान् अभिविप्रर्षे रथेन स धनञ्जयः तथैर्प्यरोचद नृपः कुबेर इव गुह्यकैः दृष्ट्वा निबद्धितं भूमौ दिवश्च्युतमिवामरं प्रेणमु पाण्डवा भीष्मं सानुघा सह सक्रिणा तत्र ब्रह्म ऋषय सर्वे देवऋष्यश्च सत्तम राजऋषयश्च तत्रासन् दृष्टुं भारतपुङ्गवं पर्वतो नारदो धौम्यो भगवान् पादरायणः बृहदस्वो भारद्वाजः सश्यो रेणुकासुतः वसिष्ठ इन्द्रपर्मतः कृधोकृत् समदोषितः कक्षिवान् कौतमोऽत्रिश्च कौशिकोऽध सुदर्शनः अन्ये च मुनयो ब्रह्मराधादयो मलाः शिष्यैरुपता आच्म्युः कश्यपाङ्घि प्रसादयः तान् समेतान् महाभागान् उपलभ्य वसूत्तमः पूजयामास धर्मज्ञो देशकालविभागवित् श्रीकृष्ण सद्गुरु महाराज की जय। कृष्णं च तत्प्रवाज्ञ आसीनं जगदीश्वरं हृदि स्थितं पूजयामास माययोपातविग्रहं पाण्डुपुत्रानुभासीनान् प्रश्रय प्रेमसङ्गतान् अभ्याचष्टानुरागास्त्रैः अन्धीभूतेन चक्षुषा अहो कष्टमहो न्यायं यत्यूयं धर्मनन्दनाः जीवितुं नार्हत क्लिष्टं विप्रधर्माच्युताश्रयाः संस्थिते तिरदे पाण्डौ हृदा पालप्रजावधूः युष्मत्कृते बहून् क्लेशान्
प्राप्तादो गवदी मुहुः सर्वं कालकृतं मन्ये भवदां च यदप्रियं सपालो यद्वशे लोको वायोरिव घनावलिः यत्र धर्मसुदो राजा कदा पाणिर्वृकोदरः कृष्णो स्त्रीकाण्डीवं चापं सुहृत्कृष्णस्तदो विपत् न ह्यस्य कर्हिचित् राजन् पुमान् वेद विदित्सिदं यत् विजिज्ञासा युक्ताः मुह्यन्ति कवयोभिः तस्मादिदं दैवतन्त्रं व्यवस्य प्रदर्शभ तस्यानुविहितो नादाः नादपाहि प्रजः प्रभो एष वै भगवान् साक्षात् आद्यो नारायण पुमान् मोहयन् मायया लोकं कूटश्चरति वृष्णिषु अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षिर्नारदः साक्षात् भगवान् कपिलो नृप यं मन्यसे माधुलेयं प्रियं मित्रं सुहृत्तमम् अगरोश्च शिवं दूतं सौहृददादसारथिम् सर्वात्मनः समदृशो हि अत्वयस्यानहङ्कृतेः तत्कृतं मदिवैषम्यं निरवत्यस्य न क्वचित् तदाप्येकान्तभक्तेषु पश्य भूभानुकम्पितं यन्मे त्यजद साक्षात् कृष्णो दर्शनमागतः भक्त्यावेश मनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः सदेव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहं लोचनोल्लसन् मुखाम्बुजो ज्ञानपदश्चतुर्भुजः सूत उवाच युधिष्ठिरस्तदा कर्ण्य शयानं शरपञ्जरे अभृजत् विविधान् धर्मान् ऋषीणां चानुशृण्वतां पुरुषस्वभाव विहितान् यदा वर्णं यदाश्रमं वैराग्यरागो बाधिभ्याम् आम्नातोभय लक्षान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगदः धर्मार्थकाममोक्षांश सहोभायान् यदा मुने नानाज्ञानेदि आसेषु वर्णयामास तत्त्ववित् धर्मं प्रवदतस्य सकालः प्रत्युपस्थितः यो योगिनश्चन्दं मृत्योः वाञ्छितस्तुतरायणः तदोपसंहृत्य किरसहस्राणिः विमुक्तसङ्गं मन आदिपूरुषे कृष्णे लसत्पीतपटे सदुर्भुजे पुरस्तेति मीलितव्यतारयत् विशुद्धया धारणया हुदा शुभः तदीक्ष्यै वासु कदा युधव्यतः निवृद्ध सर्वेन्द्रिय वृत्ति विप्रमः तुष्टावजन्यं विसृजान् जनार्दनम् श्रीभीष्मोवाच इति मदिरूपकल्पिता वितृष्णा भगवती सात्वदपुङ्गवे विभुम्नि स्वसुख उपकेते क्वचित् विहर्तुं प्रकृतिमुपेयुषि यत्भव प्रवाहकः त्रिभुवन
त्रिभुवनमगनं तमालवर्णं रविकरगौरवराम्बरं ददाने वबुरलगकुलावृदाननाब्जं विजयसखे रदिरस्तु मे नवत्या युदितुरकरोजो विदुम्र विश्वकचलित श्रम वार्यलंकृतास्ये मम निसित विभिद्यमान स्वसि विलसत् कवसेस्तु कृष्ण आत्मा सपति सखि वसो निसम्य मध्ये निजपरयोर्बलयोरदं निवेश्य स्थितवती परसैनिकायुरक्ष्णा कृतवती पार्थसखेरतिर्ममास्तु व्यवहित प्रधानमुखं निरीक्ष्य स्वजनवदात् विमुखस्य दोषबुद्ध्या कुमतिमहरात्मान आत्मविद्याय अत्यविद्यायः शरणरतिः परमस्य तस्य मेस्तु स्वनिखम् अबहाय मत्प्रतिज्ञां हृदमधिकर्तुम् अवप्लुतो रथस्थः शरणोऽप्यायाच्चलाद्गुः हरिरिव हन्तुमिपं कदोत्तरीयः सितविसिकहदो विशीर्णतदंसः क्षदक्ष परिप्लुत आददायिनो मे प्रसवम् अभिससारमत्वदार्थं सबवतु मे भगवान् कदिर्मुकुन्दः विजयरद कुटुम्ब आत्ततोत्रे त्रिदहयरस्मिनि तच्छ्रिये क्षणीये भगवति रदिरस्तु मे मुमूर्षोः यमिह निरीक्ष्य हदा कदाश्रूपं ललितकतिविलास प्रणय निरीक्षिण कल्पितोरुमानः कृतम् अनुकृत बद्य उन्मदान्तः प्रकृतिमगन् किल यस्य को भवत्वः मुनिकन नृपवर्य संगुलेन्दः सदसि युधिष्ठिर राजसूय येषाम् अर्हण मुबभेत ईक्ष्णियो मम तृषि कोसर एष आविरात्मा तमिमहम् अहमजं शरीरभाजां हृदि दृष्टितम् आत्मकल्पितानां प्रदितृषु विवनैकदार्कमेघं सम्मदिकदोऽस्मि विदूत वेदमोघः सुदोवाच कृष्ण एवं भगवती मनोवाक्दृष्टिवृत्तिभिः आत्मानम् आवेश्य सोन्दः श्वास उबारमत् सम्पत्यामानाम् आज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वबभूवुस्ते दुष्व्यां शिवदिनात्यये तत्र दुन्दुभयो नेतुः देवमानववादिताः स्वशंसु साधवे आज्ञां कात्पेदु पुष्पवृष्टयः तस्य हरणादीनि सम्प्रदेश्य भार्गव युधिष्ठिर कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टुर्मुनयो हृष्टाः कृष्णं तत् गुह्यनामभिः ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रयुयुः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयम् पितरं सान्त्वयामास गान्धारीं सदभस्विनीं पितृचानुमतो राजा
वासुदेवानुमोदितः सगारराज्यं धर्मेण पितृपैतामहं विभुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरराज्य प्रलम्बो नाम नवोऽध्यायः। हरि नमः श्री हरि नमः श्री हरि नमः। गोपिका जीवन स्मरणं गोविंदा गोविंद। सद्गुरुनाथ महाराज की जय। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। Perfectly at 3:30, so we'll stop here. We'll continue the review next class also, okay, to whoever is left in the group. Okay, thank you everyone. Bye. Thank you. Thank you, Rajesh. Rajesh, bye.